अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। विश्वेश्वरं शाम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां सिसीतां कुर्वे तर्कसङ्ग्रहदीपिका। इदानीं चिन्तनावसरः। द्रव्य गुण कर्म सामान्य विशेष समवाय अभावाः सप्तपदार्थाः। एवमेव तर्कसङ्ग्रहमूले उक्तं खलु। अत्र दीपिकायां किम् उच्यते इत्युक्ते दीपिका पदार्थान् विभजते इत्युक्ते विभजते विभजते इत्युक्ते विभागः खलु। विभागः संयोगः विभागः इति गुणः खलु इत्युक्ते अत्र विभागः गुणः न भवति। अत्र विभागः किमर्थं कथं क्रियते इत्युक्ते अवान्तरविशेषधर्मपुरस्कारेण सामान्यधर्मिप्रतिपादनं क्रियते इत्यर्थः भवति, स्वीकार्यः भवति। अवान्तरधर्मः इत्युक्ते किं भवति? व्याप्यधर्मः भवति। पदार्थाः गुणद्रव्यगुणादयः द्रव्य गुण कर्म सामान्य विशेषसमवाय अभावाः। अत्र व्याप्याः किं भवन्ति? द्रव्यत्व गुणत्व कर्मत्व एवमेव द्रव्यत्व गुणत्व कर्मत्व सामान्यत्व विशेषत्व समवायत्व अभावत्व एते भवन्ति व्याप्याः। इदानीं किं वदति? द्रव्येति पदस्य अर्थः पदार्थः। पदस्य अर्थः पदार्थः तदेव अभिधेयत्वम् इत्यपि वदामः, पदवाच्यत्वम् इत्यपि वदामः। यदा अस्माकं न्यायबोधिन्यां पठितं तदा पदजन्यप्रतीति विषयत्वम् इति तस्य लक्षणं वदामः। पदजन्य यदि पदम् अस्माकं वयं पदं शृणुमः तदानीमेव तत्पदेन किञ्चित् प्रतीयते, तदर्थः प्रतीयते, तदेव प्रतीयते। तत् विषयत्वं नाम कस्मिन् विषये ज्ञानम् अस्माकम् अस्ति तदेव विषयत्वं भवति। यदि उदाहरणार्थं जलम् आनय इति वदामः, अग्रे स्थितः कोऽपि जलम् इति पदमेव वयम् उच्चारामः खलु। जलम् इति पदं शृणुतेः सः किं करोति? उदकपात्रं स्वीकृत्य आगच्छति। सः जानाति जलस्य अर्थः एतत्, तदेव पदस्य अर्थः इति वयं वक्तुं शक्नुमः। पदजन्य अस्माकम् उच्चरितपदेन जन्यते तत् प्रतीतिः। जलम् इत्युक्ते तत् इति उच्यते खलु, तत् प्रतीतिविषयत्वमेव पदार्थः पदस्य अर्थः। पदमित्युक्ते शब्दाकारः ज्ञानजनकशब्दप्रयोगः। तस्य अर्थः किं भवति? तदेव पदार्थः इति। व्युत्पत्त्या अभिधेयत्वं पदार्थसामान्यलक्षणम् इति न्यायबोधिन्यां पदजन्यप्रतीतिविषयत्वं लक्षणम् इत्युक्तम्। अत्र व्युत्पत्त्या अभिधेयत्वं वदामः, पदवाच्यत्वं वदामः, सर्वमपि समानमेव भवति। व्युत्पत्त्या अभिधेयत्वं जगति यद्यत् वर्तते तस्य सर्वस्यापि अभिधेयत्वं वर्तते एव। सर्वपदस्यापि अर्थः किञ्चित् वर्तते, तदेव लक्षणं लभ्यते। ननु विभागादेव सप्तत्वे सिद्धे सप्तपदग्रहणं व्यर्थम् इति चेत् न अधिकसंख्या व्यवच्छेदार्थकत्वात् इति। ननु विभागादेव अत्र यदि वयं वदामः द्रव्य गुण कर्म सामान्य विशेष समवाय अभावाः पदार्थाः इति वदामः चेदपि तत्र सप्तत्वं वयं गणनादेव भवति। द्रव्यमिति एकं, गुणमिति एकं, कर्म इति एकं, सामान्यमिति एकं, विशेषमिति एकं, समवायमिति एकम्, अभावः इति एकम् इति सप्त तु सिद्ध्यते एव खलु। सप्तग्रहणं सप्तपदं तत्र किमर्थं? वैयर्थं खलु। व्यर्थेन पदं कथं तत्र उच्यते इत्युक्ते तदा न अधिकसंख्या व्यवच्छेदार्थकत्वात् इति उक्तम्। अधिकसंख्या तत्र नास्ति इति व्यावृत्तिकरणार्थमेव। सप्त इत्यस्य सप्त एव, सप्तात् अधिकं नास्ति इति वक्तुमेव तत्र सप्तपदप्रयोगः इत्युक्ते। यतः व्यर्थं सत् किञ्चित् ज्ञाप्यते, वयं व्यर्थं चिन्तयामः किञ्चित् पदं, किन्तु ग्रन्थकारेण उक्तं चेत् सङ्केतरूपेण किञ्चित् ज्ञाप्यते इति वयं स्वीकर्तुं शक्नुमः। अतः
सप्तपदार्थं सप्त एव अधिकसंख्या व्यवच्छेदार्थकत्वात् इति वयं वदामः। तदा पूर्वपक्षः वदति यदि न अतिरिक्तः पदार्थः प्रमितः वा न भवन्तः वदन्तु। प्रमितः इत्युक्ते प्रमाविषयः। यदि सप्त एव इति भवन्तः यदि सप्तग्रहणं न क्रियते चेत् सप्तपदार्थात् अधिकं वर्तते वा न वा, अधिकसंख्या व्यवच्छेदार्थकत्वात् इत्येव खलु उक्तं भवतः। व्यावृत्तिः अधिकसंख्यायाः भवति इति खलु उक्तं। तदा अन्यपदार्थम् अस्ति वा न, प्रमितः वा न, प्रमा वा न, प्रमाविषयत्वं प्रमितः भवति। यदि न आद्यः प्रमितस्य निषेधः योगः। यदि आद्यः नास्ति चेत् प्रमाविषयत्वं नास्ति, अधिकः नास्ति इति वदामः चेत् प्रमितस्य निषेधः अयोगात्। तत्र नास्त्येव खलु। तत्र यदि अस्ति चेत् प्रमितः प्रमाविषयत्वं तत्र वर्तते इति चेत् तत्र यदि अष्टमः पदार्थः वर्तते चेत् तस्य निषेधं कर्तुं शक्नुमः वा? अष्टमपदार्थः यदि वर्तते चेत् प्रमितः चेत् तत्र निषेधः कर्तुं न शक्यते, निषेध अयोगात्। न द्वितीयः प्रतियोगी प्रमितिं विना निषेध अनुपपत्तेः इति चेत् न द्वितीयः इत्युक्ते प्रमितः वा न वा। यदि प्रमितः नास्ति चेत्, यदि अष्टपदार्थः नास्ति चेत् सप्त एव पदार्थः, यदि अष्टपदार्थः नास्ति चेत् भवान् किमर्थं वदति व्यवच्छेदार्थकत्वात्? तत्र व्यवच्छेदं कथं भवति? यथा तत्र अभावबुद्धिं प्रति प्रतियोगिनः एव कारणं भवति खलु। यदि घटाभावः अस्माकं ज्ञातव्यं चेत् यद् घटः इति ज्ञानम् अस्ति चेतेव, घटः अस्ति चेतेव घटाभावः इति ज्ञातुं शक्यते। तदेव अष्टमपदार्थः वर्तते इति चेत् खलु तत्र वयं निषेधः कर्तुं शक्नुमः। अष्टमपदार्थः यदि अष्टमपदार्थः अस्ति चेत् न वक्तुं शक्नुमः। अष्टमपदार्थः एव नास्ति चेत् तत्र निषेधः किमर्थं करणीयं? द्विधा अपि यदि वयं चिन्तयामः सप्तपदार्थः व्यर्थमेव इति चेत् न पदार्थत्वं द्रव्यादिसत्ता अन्यतमत्व व्याप्यम् इति व्यवच्छेदार्थकत्वात् सप्तग्रहणम् इत्युक्ते। द्रव्यादिसत्ता एतदेव न्यायबोधिन्यामपि उक्तं। तत्र सप्तग्रहणं पदार्थत्वं द्रव्यादिसत्ता अन्यतमत्व व्याप्यम् इति व्याप्तिलाभाय इति अस्माभिः पठितमेव अस्ति। तत्र यदि वदामः तत्र पर्वतः वन्यमान् इति वदामः चेत् पर्वतः तत्र अस्माकम् उद्देश्यः भवति। तत्र वह्निः किं भवति? विधेयः भवति। तदैव अत्र किं भवति? द्रव्यादयः उद्देश्यं भवति। सप्तत्वं सप्त इति विधेयः भवति। तदा किं भवति? अस्माकम् उद्देश्यतावच्छेदक उद्देश्यता पदार्थे वर्तते। द्रव्यादिपदार्थ सप्तपदार्थ इति उक्तं खलु। पदार्थः अस्माकम् उद्देश्यः, सत्ता इति ग्रहणम् अस्माकं विधेयः, पदार्थत्वं उद्देश्यता पदार्थे वर्तते। सप्तत्वं तदा किं भवति? असतिबाधके उद्देश्यतावच्छेदक व्यापकत्वं विधेये भासते इति नियमः अस्ति। यदा अस्माकम् असतिबाधके उद्देश्यता कुत्र वर्तते? उद्देश्यता पदार्थे वर्तते। उद्देश्यता अवच्छेदकत्वं पदार्थत्वं वर्तते। तस्य व्यापकत्वं विधेये भासते। तस्य व्यापकत्वं नाम द्रव्यादिसत्ता अन्यतमत्वं। तदेव द्रव्यादिसत्ता अन्यतमत्वं। व्यापकता सत्य अन्यतमत्वे वर्तते। अन्यतमत्वं नाम भेदकूटावच्छिन्न प्रतियोगिता अभावः एव अत्र इति द्रव्यादिसत्ता अन्यतमत्वम् इति वदामः चेत् द्वयोः यदि सप्तभिन्नभिन्नत्वम् इति वक्तव्यं न, सप्तभिन्नभिन्नत्वम् इति अप्रसिद्धः, तदा वक्तुं न शक्यते। कथं सप्त अन्यतमत्वव्याप्तिनिश्चयः इति चेत् न, द्रव्यादिसप्त अन्यतमत्वं नाम द्रव्यादिभेदसप्तक अभाववत्वं। द्रव्यादिसप्तभेदकं यदि द्रव्यादिभेदं कुत्र सिद्ध्यते? द्रव्यादिभेदसप्तकं वर्तते वा? सप्तपदार्थाः वर्तते, स्वस्य भेदः स्वस्मिन् न वर्तते, द्रव्यस्य भेदः द्रव्येन वर्तते। अतः द्रव्यस्य भेदः
अवशिष्ट षट्सु वर्तते, षट्के वर्तते। तदैव गुणस्य भेदः गुणे वर्तते वा इत्युक्ते न, तत्रापि षड्भेदाः एव भवन्ति। तदेव कुत्रापि स्वीकरोतु, सामान्ये विशेषे समवाय अभावे स्वस्य स्वस्मिन् भेदः नास्ति खलु, अतः द्रव्यादिभेदसप्तक अभावत्वमेव वर्तते इति वक्तुमेव तत्र सप्तपदग्रहणं किञ्चित् यदि व्यर्थं सत् किञ्चित् ग्रन्थकारेण उक्तम् इति अस्माकं भासते चेत् एवं किञ्चित् ज्ञापयति। अत्र द्रव्यादिभेदसप्तक अभाववत्वम् इत्येव स्वीकरणीयं, तदर्थमेव सप्तपदस्य प्रयोगम् अत्र आसीत्। एवमेव अग्रेपि द्रष्टव्यं, यत्र नवद्रव्याणि इति वदामः, पञ्चकर्माणि इति वदामः, सर्वत्रापि यत्र संख्यारूपे एवं वदामः, सर्वत्रापि एवमेव अन्यतमत्वम् अन्यतरत्वं कुत्र वर्तते, अन्यतमत्वं तत्र भिन्नभिन्नत्वं न इति नास्ति, भेदकूट तत्र किं वदामः वयं, भेदकूट अवच्छिन्न प्रतियोगिताके भेदः वर्तते इत्येव। अन्यथा अन्यतमत्वं नाम सर्वत्र प्रत्येकस्य वर्तते एव। अन्यतमत्वे द्रव्यत्वमपि वर्तते, गुणत्वमपि वर्तते, कर्मत्वमपि वर्तते, सर्वमपि वर्तते एव। धन्यवादाः, नमस्काराः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।